अथ श्री गोपाल सहस्रनाम स्तोत्र। ओम क्लीमदेव कामदेव काम बीज शिरोमणि श्री गोपालो महीपाल सर्व वेदांग पारकः धरणे पालको धन्य पुंडरीक सनातन गोपतिर्भूपति शास्ता प्रहर्ता विश्वतो मुखः आदिकर्ता महाकर्ता महाकाल प्रतापवान जगत जीवो जगत धाता जगत भर्ता जगत पशु मत्स्यो भीमः कुहू भर्ता हर्ता वारा मूर्तिमान नारायणो ऋषिकेशो गोविंदो गरुड़ध्वजः गोकुलेन्द्रो महाचंद्रः शर्वरी प्रियकारकः कमलामुखलोलाक्ष पंडरीक शुभावः दुर्वासा कपिलो भौमः सिंधुसागर संगमः गोविंदो गोपतिर्गोत्रः कालिंदी प्रेमपूरकः गोपस्वामी गोकुलेन्द्रो गोवर्धन वरप्रदः नन्दादि गोकुल त्राता दाता धारित्री भंजनः सर्वमंगल दाता च सर्वकाम प्रदायकः आदिकर्ता महीभर्ता सर्वसागर सिंधुजः गजगामी गजोद्धारी कामी कामकलानिधिः कलंकरहितश्चंद्रो बिम्बाश्चो बिम्बसत्तमः मालाकारः कृपाकारः कोकिलास्वरभूषणः रामो नीलांबरो देवो हलेन्दुरुदममर्दनः सहस्राक्षापुरी भेत्ता महामारी विनाशनः शिव शिवतमोभेत्ता बलाराति प्रपूजकः कुमारी वरदायी च वरेण्यो मीनकेतनः नरो नारायणो धीरो राधापतिरुदारधि श्रीपति श्रीनिधि श्रीमान् महापति प्रधिराजः वृन्दापति कुलग्रामी धामी ब्रह्म सनातनः देवती रमणो रामश्चञ्चलश्चारुलोचनः रामायण शरीरोऽयं रामी राम सीतापतिः शर्वर शर्वरी शर्व सर्वत्र शुभदायकः राधा राधयितो राधी राधा चित्तप्रमोदकः राधा रतिसुखोपेतो राधा मोहन तत्परः राधा वशीकरो राधा हृदयाम्भोज षट्पदः राधा लिंगन सम्मोहो राधा नर्तन कौतुकः राधा संजात संप्रीति राधा काम फलप्रदः वृन्दापतिः कोशनिधिः कोकशोक विनाशकः चंद्रापतिश्चंद्रपतिश्चंदको दंड भंजनः रामो दाशरथी रामो भृगुवंश समुद्भवः आत्मा रामो जितक्रोधो मोहो मोहांध भंजनः वृषभानुर्भवो भावः काश्यपिः करुणानिधिः कोलाहलो हलिहालि हेली हरधर प्रियः राधामुखाब्जमार्तण्डो भास्करोऽविजो विधुः विधिर्विधाता वरुणो वारुणो वारुणि प्रियः रोहिणी हृदयानंदी वसुदेवात्मजोपली नीलांबरो रोहिणेयो जरा संतवधोमलः नागो नवांभो विरुदो वीरहावरदो बली गोपथो विजयी विद्वान् शिपिविष्टसनातनः हर्षुडामवचो ग्राही वरग्राही श्रृगालः तमघोषोपदेष्टा च रथग्राही सुदर्शनः वीरपत्नी यशस्त्राता जरा व्याधि विघातकः द्वारकावास तत्पज्ञो हुताशन वरप्रदः यमुना वेग संहारी नीलांबरधर प्रभुः विभूषरासनो धन्वी गणेशो गणनायकः लक्ष्मणो लक्षणो लक्ष्यो रक्षो वंश विनाशनः वामनो वामनी भूतो भवनो वमनारुहः यशोदानन्दनः कर्ता यमलार्जुन मुक्तिदः उलूखली महामानी दामबद्धा वैषमी भक्तानुकारी भगवान् केशवो चलधारकः वृषासुर विघातकः अघासुर विनाशी च पूतना मोक्षदायकः कुब्जा विनोदी भगवान् कर्षमृत्युर्महामखी अश्वमेधो वाजपेयो गोमेधो नरमेधवान् गन्धर्वकोटिलावण्यश्चन्द्रकोटि सुशीतलः रविकोटिप्रतीकाशो वायुकोटि महाबलः ब्रह्मा ब्रह्माण्डकर्ता च कमलावाञ्छितप्रदः कमला कमलाक्षश्च कमलामुखलोलुपः कमला व्रतधारी च कमलाभ पुरन्दरः सौभाग्याधिकचित्तोऽयं महामायी महोत्कटः तारकारी सुरत्राता मारी चक्षुभकारकः
विश्वामित्र प्रियोदान्तो रामो राजीवलोचनः लंकाधिपकुलध्वंसे विभीषणवरप्रदः सीतानन्दकरो रामो वीरो वारिधिबन्धनः खरदूषणसंहारी साकेतपुरवासनः चन्द्रावलीपतिः कूलः केशी कंसवधूमरः माधवो मधुहा माध्वी माध्वीको माधवो मधुः मुञ्जाटवीगाहमानो धेनुकारिर्धरात्मजः वंशीवटविहारी च गोवर्धनवनाश्रयः तथा तालवनोद्देशी भाण्डीरवनशङ्खः प्रणावर्तकथाकारी वृषभानुसुतापतिः राधा प्राणसमो राधा वदनाब्ज मधुव्रतः गोपीरञ्जनदेवज्ञो लीलाकमलपूजितः क्रीडाकमलसन्दोहो गोपिकाप्रीतिरञ्जनः रञ्जको रञ्जनो रङ्गो रङ्गी रङ्गमहीरुहः आवह कामारि भक्तोऽयं पुराणपुरुषः कविः नारदो देवलो भीमो बालो बालमुखाम्बुजः अम्बुजाक्षो ब्रह्मसाक्षी योगी दत्तवरो मुनिः पर्वतो ग्रामो नदी पवनवल्लभः पद्मनाभस्सुरज्येष्ठो ब्रह्मा रुद्रो हि भूषितः गणानां त्राणकर्ता च गणेशो ग्रहिलो ग्रहे गणाश्रयो गणाध्यक्षः क्रोटीकृत जगत्त्रयः यादवेन्द्रो द्वारकेन्द्रो मधुरा वल्लभो धुरी भ्रमरः कुन्दली कुन्ती श्रुतरक्षे महामखी यमुना वरदाता च काश्यपश्य वरप्रदः शङ्खचूडबधोद्दामो गोपीर्क्षणतत्परः पाञ्चजन्यकरो रामी त्रिणामी वनजो जयः फाल्गुणः फाल्गुणसखो विराधवधकारकः रुक्मिणी प्राणनाथश्च सत्यभामा प्रियङ्करः अल्पवृक्षो महावृक्षो दानवृक्षो महाबलः अङ्कुशो भूषरो भामो भामको भ्रामको हरिः सरलः शाश्वतो वीरो यदुवंशी शिवात्मकः प्रद्युम्नो बलकर्ता च प्रहर्ता दैत्यः प्रभुः महाधनो महावीरो मनमाला हि भूषणः तुलसीदाम सौभाग्यो जालन्धर विनाशनः शूढः शूढ्यो मृकण्डश्च भास्करो विश्वपूजितः हृदिस्तमोहावह्निश्च बाढवो बडवानलः दैत्यदर्प विनाशी च गरुडो गरुडाग्रजः गोपीनाथो महीनाथो वृन्दानाथो वरोधकः प्रपञ्चे पञ्चरूपश्च लता गुल्मश्च गोपतिः गङ्गा च यमुना रूपो गोदावेत्रवती तथा कावेरी नर्मदा तापी गण्डकी सरयुस्तथा राजसस्तामसस्तत्वी सर्वाङ्गी सर्वलोचनः सुधामयो मृतमयो योगिनी वल्लभः शिवः बुद्धो बुद्धिमतां श्रेष्ठो विष्णुर्जिष्ठश्च चीपतिः वंशी वंशधरो लोको विलोको मोहनाशनः रवरावो रघो रावो बालो बालबलाहकः शिवो रुद्रो नलो नीलो लाङ्गलीलाङ्गलाश्रयः पारदः पावनो हंसो हंसारूढो जगद्पतिः मोहिनी मोहनो मायी महामायो महामखी वृषो वृषाकवि काल काली दमनकारकः कुब्जा भाग्यप्रदो वीरो रजकक्षयकारकः कोमलो वारुणो राजा जलजो जलधारकः धारकः सर्वपापघ्नः परमेष्ठे पितामहः खड्गधारी कृपाकारी राधारमणसुन्दरः द्वादशारण्यसम्भोगी शेषनागफणालयः कामश्यामसुखश्रीदश्रीपति श्रीनिधिकृतिः हरिर्हरो नरो नारो नरोत्तम इषुप्रियः गोपाली चित्तहर्ता च कर्ता संसारतारकः आदिदेवो महादेवो गौरी गुरुरनाश्रयः साधुर्मधुर्विदाधाता भाता क्रूरपरायणः रूलम्बीजः यग्रीवो वाननारिर्वनाश्रयः वनाध्यक्षो महावेद्यो महामुनिः श्यमन्तकमणिप्राज्ञो विज्ञो विघ्नविघातकः गोवर्धनो वर्धनीयो वर्धनी वर्धनप्रियः वर्धन्यो वर्धनो वर्धी वार्धिन्य सुमुखप्रियः वर्धितो वृद्धको वृद्धो वृन्दारकजनप्रियः गोपालरमणि भर्ता साम्बकुष्ठविनाशनः रुक्मिणी हरणप्रेम प्रेमी चन्द्रावलीपतिः श्रीकर्ता विश्वभर्ता च नरो नारायणो बली गणो गणपतिश्चैव दत्तात्रेयो महामुनिः व्यासो नारायणो दिव्यो भव्यो भामुकधारकः सहस्रेशं
शिवं भद्रं भावुकं भविकं शुभं शुभात्मकः शुभस्वास्ता प्रशास्ता मेघनादः ब्रह्मण्यदेवो दीनानाम् उद्धारकरणक्षमः कृष्णः कमलपत्राक्षः कृष्णः कमललोचनः कृष्णः कामी सदा कृष्णः समस्तप्रियकारकः नन्दो नन्दी महानन्दी मादी मादनक किली मिली हिली किली गोली गोलो गोलालयो गुली भुग्गुली मारकी शाखी वटः पिप्पलकः कृति लेच्छः कालहर्ता च यशोदा यश एव च अच्युतः केशवो विष्णुर्हरिः सत्यो जनार्दनः हंसो नारायणो लीलो नीलो भक्तिपरायणः जानकी वल्लभो रामो विरामो विघ्ननाशनः सहस्रांसुर्महाभानुर्वीरबाहुर्महोदधिः समुद्रोऽब्धिरकूपारः पारावारः शरित्पतिः गोकुलानन्दकारी च प्रतिज्ञापरिपालकः सदा रामः कृपारामो महारामो धनुर्धरः पर्वतः पर्वताकारो गयो गेयो द्विजप्रियः अम्बलाश्वतरो रामो रामायणप्रवर्तकः द्योर्दिवो दिवसो दिव्यो भव्यो भाविभयापहः पार्वती भाग्यसहितो भ्राता लक्ष्मीविलासवान् विलासी साहसी सर्वी गर्वी गर्वितलोचनः मुरारिर्लोकधर्मज्ञो जीवनो जीवनान्तकः यमो यमादर्यमनो यामी यामविधायकः वंशुली पांशुली पांसुः पाण्डुरर्जुनवल्लभः ललिता चन्द्रिका माली माली मालाम्बुजाश्रयः अम्बुजाक्षो महायक्षो दक्षश्चिन्तामणिप्रभुः मणिर्दिनमणिश्चैव केदारो बदराश्रयः बदरी वन सम्प्रीतो व्यासः सत्यवती सुतः अमरारी निहन्ता च सुधा सिन्धुर्विधूदयः चन्द्रो रविः शिवः शूली चक्री चैव गदाधरः श्रीकर्ता श्रीपति श्रील श्रीदेवो देवकी सुतः श्रीपतिः पुण्डरीकाक्षः पद्मनाभो जगत्पतिः वासुदेवो प्रमेयात्मा केशवो गरुडध्वजः नारायणः परं धाम देवदेवो महेश्वरः चक्रपाणि कलापूर्णो वेदवेद्योदयानिधिः भगवान् सर्वभूतेषु गोपालः सर्वपालकः अनन्तो निर्गुणो अनन्तो निर्विकल्पो निरञ्जनः निराधारो निराकारो निराभाषो निराश्रयः प्रणवातीतो मुकुन्दः परमेश्वरः क्षणावनिः सार्वभौमो वैकुण्ठो भक्तवत्सलः विष्णुर्दामोदरः कृष्णो माधवो मधुरापतिः देवकी गर्भसम्भूतो यशोदावत्सलो हरिः शिवः सङ्कर्षणः शम्भुर्भूतनाथो दिवस्पतिः अव्ययः सर्वधर्मज्ञो निर्मलो निरुपद्रवः निर्वाणनायको नित्यो नीलजीमूतसन्निभः कराक्षयश्च सर्वज्ञः कमलारूपतत्परः ऋषिकेश पीतवासो वसुदेवप्रियात्मजः नन्दगोपकुमारार्यो नवनीताशनप्रभुः पुराणपुरुषश्रेष्ठः शङ्खपाणिः सुविक्रमः अनिरुद्धश्चक्ररथः शार्ङ्गपाणिश्चतुर्भुजः गदाधरसुरार्तिघ्नो गोविन्दो नन्दकायुधः वृन्दावनचरशोणिर्वेणुवाद्यविशारदः वृन्दावर्तान्तको भीमो साहसो बहुविक्रमः शकटासुरसंहारी वकासुरविनाशनः केतुकासुरसङ्घातभूतनारिकेसरी पितामहो गुरुः साक्षी प्रत्यगात्मा सदाशिवः अप्रमेय प्रभु प्राज्ञो प्रतर्क्य स्वप्नवर्धनः धन्यो मान्यो भवो भावो धीरः शान्तो जगद्गुरुः अन्तर्यामीश्वरो दिव्यो देवज्ञो देवता गुरुः क्षीराब्धिशयनो धाता लक्ष्मीवान् लक्ष्मणाग्रजः धात्रीपतिरभेयात्मा चन्द्रशेखर पूजितः लोकसाक्षी जगच्चक्षुः पुण्यचारित्र्यकीर्तनः कोटिमन्मथ सौन्दर्यो जगन्मोहन विग्रहः मन्दस्मिततमो गोपो गोपिका परिवेष्टितः फुल्लारविन्दनयनश्चानुरान्धनिषूदनः हिन्दीवरदलश्यामो वर्ही वर्हावतंसकः मुरलीलीनाह्लादो दिव्यमालाबलाश्रयः सुकपोलयुगः शुभ्रूयुगलः सुललाटकः कम्बुग्रीवो विशालाक्षो
लक्ष्मीवान् शुभलक्षणः हीनवक्षाश्चतुर्वाहुश्चतुर्मूर्तिस्त्रिविक्रमः कलङ्करहितशुद्धो दुष्टशत्रुर्निवर्हणः किरीटकुण्डलधरः कटकाङ्गदमण्डितः मुद्रिकारिघोरनोपेतः कटिसूत्रविराजितः मञ्जीररञ्जितपदः सर्वाभरणभूषितः विन्यस्तपादयुगलो दिव्यमङ्गलविग्रहः गोपिकानयनानन्दः पूर्णचन्द्रनिभाननः समस्तजगदानन्दः सुन्दरो लोकनन्दनः यमुनातीरसञ्चारी राधामन्मथवैभवः गोपनारी प्रियोदान्तो गोपीवस्त्रापहारकः श्रृङ्गारमूर्तिश्रीधामा तारको मूलकारणम् सृष्टिसंरक्षणोपाय क्रूरासुरविभञ्जनः नरकासुरहारी च मुरारिर्वैरिमर्दनः आदितेय प्रियो दैत्य भीकरश्चेन्दुशेखरः धराशम्भकुलध्वंसी केङ्कंशारातिः सुविक्रमः पुण्यश्लोकः कीर्तनीयो यादवेन्द्रो जगन्नुतः रुक्मिणीरमणः सत्य भामा जाम्बवति प्रियः मित्रवृन्दानाग्निजीता लक्ष्मणा समुपासितः सुधाकरकुले जातो नन्तप्रबलविक्रमः सर्वसौभाग्यसम्पन्नो द्वारकायामुपस्थितः भद्रासूर्यसुतानाथो लीलामानुषविग्रहः सहस्रषोडशस्त्रीषु भोगमोक्षैकदायकः वेदान्तवेद्यः संवेद्यो वैद्यब्रह्माण्डनायकः गोवर्धनधरो नाथ सर्वजीवदयापरः मूर्तिमान् सर्वभूतात्मा आर्तत्राणपरायणः सर्वज्ञः सर्वसुलभः सर्वशास्त्रविशारदः षड्गुणैश्वर्यसम्पन्नः पूर्णकामो धुरन्धरः महानुभावः कैवल्योदायको लोकनायकः आदिमध्यान्तरहितः शुद्धसात्त्विकविग्रहः असमानः समस्तात्मा सर्वागतवत्सलः उत्पत्तिस्थितिसंहारकारणं सर्वकारणम् गम्भीरः सर्वभावज्ञः सच्चिदानन्दविग्रहः विश्वक्षेणः सत्यसन्धः सत्यवान् सत्यविक्रमः सत्यव्रतः सत्यसज्ञः सर्वधर्मपरायणः आपन्नार्तिप्रशमनो द्रौपदीमान् रक्षकः गन्धर्वजननप्राज्ञो जगन्नाटकवैभवः भक्तिवश्यो गुणातीतः सर्वैश्वर्यप्रदायकः घोषसुतद्वेषी बाणबाहो विखण्डनः भीष्मभक्तिप्रदो दिव्यः कौरवान्वयनाशनः कौन्तेयप्रियबन्धुश्च पार्थश्चन्दनसारथिः नारसिंहो महावीरस्तम्भजातो महाबलः प्रह्लादवरदः सत्यो देवपीज्यो भयङ्करः उपेन्द्र इन्द्रावरजो वामनो बलिबन्धनः गजेन्द्रवरदः स्वामी सर्वदेव नमस्कृतः शेषपर्यङ्कशयनो वैनतेय रथोजयी अव्याहतबलेश्वर्य सम्पन्नः पूर्णमाशः योगेश्वरेश्वरः साक्षी क्षेत्रज्ञो ज्ञानदायकः योगहृत्पङ्कजावासो योगमाया समन्वितः नादबिन्दूकलातीतश्चतुर्वर्गफलप्रदः सुषुम्नामार्गसञ्चारी देहस्यान्तरसंस्थितः देहेन्द्रियमणःप्राणः साक्षी चेतप्रसादकः सूक्ष्मसर्वगतो देहि ज्ञानदर्पणगोचरः तत्त्वत्रयात्मको व्यक्तः कुण्डली समुपाश्रितः ब्रह्मण्यः सर्वधर्मज्ञः शान्तो दान्तो दत्तक्लमः श्रीनिवासः सदानन्दो विश्वमूर्तिर्महाप्रभुः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् समस्तभुवनाधारः समस्तप्राणरक्षकः समस्तसार्वभावज्ञो गोपिकाप्राणवल्लभः नित्योत्सवो नित्यसोक्षो नित्यश्रीर्नित्यमङ्गलः व्यूहार्जितो जगन्नाथ श्रीवैकुण्ठपुराधिपः पूर्णानन्दघनीभूतो गोपवेषधरो हरिः कोमलः शान्तविग्रहः गोपाङ्गणावृतो नन्दो वृन्दावनशमाश्रयः वेणुवादरतः श्रेष्ठो देवानां हितकारकः बालक्रीडा समासक्तो नवनीतस्य तस्करः गोपालकामिनीचारश्चोरचारशिखामणिः भरज्योतिः पराकाशः परावासः परिस्फुटः अष्टादशाक्षरो मन्त्रो व्यापको लोकपावनः सप्तकोटिमहामन्त्र शेखरो देवशेखरः विज्ञानज्ञानसन्धानस्तेजो राशिर्जगत्पतेः भक्तलोकप्रसन्नात्मा
भक्तमंदार विग्रह भक्तदारिद्र्यदमनो भक्तानां प्रीतिदायक भक्ताधीनमना पूज्यो भक्तलोक शिवंकरः भक्ताभीष्टप्रद सर्वा भक्ता सम्मोहन तंत्रे पार्वतीश्वर संवादे श्री गोपाल सहस्रनाम स्तोत्रम की जय जय श्री हरि वंश।